श्रीगुरुभ्यो नमः। ॐ नमो नारायणाय। नारायणीयम् अथ त्रिषष्टितमं दशकम्। ददृशिरे किल तत्क्षणमक्षतस्थिमितभृञ्जितकम्पितदिक्कटाः सुषमया भवदङ्गतुलाङ्गताः व्रजपदो परिवारिधरास्त्वया विपुलकरकमिश्रैस्तूयधारानिपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजित शृण्वन्मा बिभीतेत्यबाणीः कुलैः खलु गोत्रो दैवतं गोत्रशत्रोः विहतिमिह सरुन्ध्यात् को नु वः संशयोऽस्मिन् इति सहसितवाधी देवगोवर्धनाद्रिं त्वरितमुदमुमूलो मूलतो बालदोर्भ्यां तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान्धेनुगोपानधस्तात् उपनिदधदत्ता हस्तपद्मेन शैलम् भवति विधृतशैले बालिकाभिर्वयस्यैः अपि विहितविलासं केलिलापादिलोले सविधमिलितधेनोरेकहस्तेन कण्डो यति सति पशुपालास्तोषः मैषन्त सर्वे अतिमहान् गिरिरेष तु वामके करसरोरुहितं धरते चिरम् किमिदमद्भुतमद्विबलन्विति त्वदवलोकिभिराकधिगोपकैः अहहदाष्ट्यममुप्यवटोर्गिरिं व्यतितबाहुरसावरोपयेत् इति हरित्वयि बद्धविगर्हणः दिवससप्तकमुग्रमवर्षयत् अचलति त्वयि देवपदात्पदं गलितसर्वजले च घ्नोत्करे अपहृते मरुतां पतिः त्वदभिशङ्कितदिः समुपाद्रवत् धरणिमेव पुरा धृतवानसि क्षितिधरोद्धरणे तव कश्रमः इति नुतश्रिदशः कमलापते गुरुपुरालय पालय माङ्गदात् इति श्रीमन्नारायणीये गोवर्धनोद्धारणवर्णनं नाम त्रिषष्टितमं दशकं समाप्तं। नारायण अखिलगुरो भगवन्नमस्ते। गुरुभ्यो नमः।